धीरात्वस्य महिना जनों शिवियस्तस्तं भरोदासी चिदुर्वी प्रनाकमृष्वं नो नुदे बृहन्तं द्विता नक्षत्रं पप्रथच्च भूम उत स्वया तन्वा आसंवादे तत्कदान्वा अन्तर्वरुणे भुवानि किं मे हव्यमहृणा नो जुषेत कदा मृळीकं सुमना अभिख्यम् पृच्छेतदेनो वरुण दिदृक्षूपो येमि चिकितुषो विपृच्छम् समानमिन्मे कवयश्चिदाहुरयं हतुभ्यं वरुणो हृणीते किमाग आसवरुणज्येष्ठं यत्स्तोतारं जिघांससि सखायम् प्रतन्मे वोचो दुर्लभस्वधावो वत्वानेन नमसा तुरईयाम् अवद्रुग्धा निपित्र्या आसृजानो वया वयं च कृमा तनुभिः अवराजन् पशुतृपन्नतायुं सृजा वत्सन्नदां नो वसिष्ठम् न सस्वो दक्षो वरुणधृतिः सासुरा मन्युर्बिभिद को अचित्तिः अस्तिज्या यहान्कनीयसमुपारे स्वप्नश्च नेदनृतस्य प्रयोता अरन्दासो न मिल्हुषे करान्यहं देवाय भूर्न एनागाः अचेतयदचितो देवो अर्यो गृत्सं राये कवितरोजुनाति अयं सुतुभ्यं वरुणस्वधावो हृदिस्तो उपश्रितश्चिदस्तु क्षन्नः क्षेमेशमुयोगे नो अस्तु यूयं पात स्वस्तिभिः सदा नः हरिः ॐ।